हरः ॐ नमः सहमानाय विव्याधिन अव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिनि शुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो नीचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिगागं सद्भो मुष्णुतां पतये नमो नमो सीमद्भो नक्तं चरद्भ्यः प्रकृतानां पतये नमो नमो उष्णीषिणे गिरिचरयाकुलञ्चानां पतये नमो नम इषुमद्भो धन्वाविभ्यश्च वो नमो नमो आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयुश्चद्भो विसृजद्भश्च वो नमो नमोऽस्यद्भो विद्यग्भश्च वो नमो नम आसीनेभ्यः स्तयानेभ्यश्च वो नमो नम स्वपद्भो जाग्रद्भश्च वो नमो नमस्तिष्ठद्भो धावद्भश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः ॐ शं च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मा संविश्च मे ज्ञातं च मे सुच्च मे प्रसुच्च मे क्षीरं च मे लयश्च मा ऋतं च मे मृतं च मे यक्षं च मे नाम यश्च मे जीवातुश्च मे दीर्घायुत्तं च मे नमितं च मे अभयं च मे सुगं च मे शयनं च मे सुसा च मे सुदिनं च मे इति तृतीयोऽनुवाहकः श्रीसाम्बाय नमः।